ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं पञ्चाशीतितमं दशकं जरासन्धवधवर्णनं शिशुपालवधवर्णनं च। ततो मगधभूभृता चिरनिरोधसंक्लेशितं शताष्टकयुतायुतद्वितयमीश भूभृताम् अनाथशरणाय ते कमपि पूरुषं प्राहिनोत् अयाचत समागत क्षपणमेव किं भूयसा। इयासुरभिमागधन् तदनु नारदोदीरितात् युधिष्ठिरमखोद्यमात् उभयकार्य पर्याकुलः विरुद्धजयिनोध्वरादुभयसिद्धिरित्युद्धवे शशांसुषि निजैः समं पुरमियेथ युधिष्ठिरम्। अशेषदयितायुते त्वयि समागते धर्मजः विजित्य सहजैर्महीं भवतपाङ्गसंवर्धितैः श्रियं निरुपमां वहन् अहह भक्तदासायितं भवन्तमयि मागधे प्रहितवान् स भीमार्जुनम्। गिरिव्रजपुरङ्गतास्तदनु देवयूयन्त्रयोः यया च समरोत्सवं द्विजमिषेण तमागधम्। अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष्य सहजिष्णुना त्वमपि राजयुध्वा स्थितः। अशान्तसमरोद्धतं विटपपाटनसंज्ञया निपात्य जरससुतं पवनजेन निष्पाटितं विमुच्य नृपदीन्मुदा समनुगृह्य भक्तिं परां दिदेशितगतस्पृहानपि च धर्मगुप्त्यै भुवः प्रचक्रुषि युधिष्ठिरे तदनु राजसूयाध्वरं प्रसन्नभृतकी भवत् सकलराजकव्याकुलं। त्वमप्ययि जगत्पते द्विजपदावने जातिकं चकर्थ किमु कथ्यते नृपवरस्य भाग्योन्नतिः। ततः सवनकर्मणि प्रवरमग्रपूजाविधिं विचार्य सह देववागनुगतः स धर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ। ततः सपदि चेदिपो मुनिनृपेषु तिष्ठत्स्वहो सभा जयति को जडः पशुपदुर्दुरूटौ वटुम् इति त्वयि स दुर्वचो विदतिमुद्वमन्नासनात् उदापतदुदायुधः समपतन्नमुं पाण्डवाः निवार्य निजपक्षगान् अभिमुखस्य विद्वेषिणः त्वमेव जघृषे शिरो तनुजदारिणा स्वारिणा जनुस्त्रितयलब्धया सततचिन्तया शुद्धधीः त्वया परमेकता मदृतयोगिनां दुर्लभाम्। ततः सुमहीते त्वया क्रतुवरे निरूढे जनः ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् कलसतु सुयोधना
दुतमनासपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमादभ्रमीत् तदा हसितमुत्थितन् द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि तावदुज्जृम्भयन् धराभरनिराकृतौ सपदि नाम बीजौ वपन् जनार्दनमरुत्पुरी निलय पाहि मामामयात् इति श्रीमन्नारायणीये जरासन्धवधवर्णनं शिशुपालवधवर्णनं चेति पञ्चशीतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।